सर्वेभ्यः व्योमसंस्कृतपाठशालायाः लघुसिद्धान्तकौमुदी द्वितीयभागे दशमाध्यायस्य पञ्चमः पाठः. अद्य वयं तकारान्तशब्दानां रूपसिद्धेः अध्ययनम् अनुवर्तयामः. येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः. वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं. नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्. गतपाठे अस्माभिः महत् तथा धीमत् शब्दयोः रूपाणि कथं सिद्ध्यन्ति इति दृष्टं. महत् इति उणादिप्रत्ययान्तशब्दः, यत्र शत्रुवद्भावः उणादिसूत्रेण विधीयते. तेन सर्वनामस्थाने उगिरचां सर्वनामस्थाने धातोः इत्यनेन नुमागमः भवति. अपि च नुमागमे कृते सान्तमहतस्संयोगस्य इत्यनेन नकारस्य उपधाभूतः यः अकारः तस्य दीर्घः भवति असम्बुद्धौ सर्वनामस्थाने. अतः महान्, महान्तौ, महान्तः, महान्तं, महान्तौ इति रूपाणि. सम्बुद्धौ नुम् भवति, दीर्घः न भवति. धीमत् शब्दे तु अत्वसन्तस्य च धातोः इत्यनेन असम्बुद्धौ सौ एव उपधादीर्घः भवति. अतु मतुप् प्रत्ययान्तः, अतः अत्वन्तः अस्ति इत्यतः उपधादीर्घः सौ एव धीमान् इति. अन्यत्र सर्वत्र सर्वनामस्थाने केवलं नुमागमः, धीमन्तौ, धीमन्तः इत्यादि. शसः आरभ्य उभयोः समानरीत्या रूपाणि पदान्ते जष्ट्वं भवति इति. इदानीम् अग्रे अनुवर्तयामः. भवत् शब्दः अस्ति. वस्तुतः भवत् इति शब्दद्वयं सिद्ध्यति. प्रथमम् अत्र वदति लघुसिद्धान्तकौमुदीकारः, भातेर्डवतुः डित्वसामर्थ्यानभस्यापि टेर्लोपः इति. भा इति धातुः अस्ति, भाति इति, भादीप्तौ इति धातुः. तस्मात् डवतु इति उणादिप्रत्ययः, भातेर्डवतुः इत्येव सूत्रं. भाधातोः डवतु इति प्रत्ययः भवति. डवतु इत्यत्र डकारस्य चुटु इत्यनेन इत्संज्ञा भवति. उकारस्य उपदेशे जनुनासिक इत् इत्यनेन उभयोः लोपः भवति, अतः अवत् इति शिष्यते. अत्र विशेषः टेः इति सूत्रेण टि लोपः. भा इत्यत्र टिसंज्ञकं भवति, आकारः एव, तस्य लोपः क्रियते टेः इति सूत्रेण. किन्तु अत्र कश्चिद् विशेषः. टेः इति सूत्रे डिति इति अनुवृत्तिः अस्ति. डिति परे टेः लोपः. किन्तु न केवलं तत्, इदं सूत्रं भस्य इत्यधिकारे अस्ति. अतः डिति परे भस्य अङ्गस्य टेः लोपः इत्येव सूत्रार्थः. भसंज्ञा अपेक्ष्यते अङ्गस्य. अत्र भसंज्ञा नास्ति. भसंज्ञा कदा भवति? यचिभं. यकारादिषु अजादिषु स्वादिप्रत्ययेषु स्वौजस् इत्यारभ्य चतुर्थाध्याये सुऔजस् इत्यादि ये प्रत्ययाः, ततः सुप्रत्ययाः, स्त्रीप्रत्ययाः, तद्धितप्रत्ययाः, एतेषु परेषु एव भसंज्ञा भवति. धातुभ्यः विधीयमानानां कृत्प्रत्ययानां वा उणादिप्रत्ययानां वा विषये भसंज्ञायाः प्रसक्तिः नास्ति. अतः अत्र भसंज्ञा नास्ति. किन्तु तत्र टिलोपः क्रियते. कथम् इति चेत्, डित्वसामर्थ्यात् अभस्यापि टेः लोपः. इयं पङ्क्तिः सिद्धान्तकौमुद्यां, लघुसिद्धान्तकौमुद्यां बहुधा दृश्यते. तत्र डकारः इत्सम्यकः अस्ति डवतु इति. डित्वसामर्थ्यात् यत्र कुत्रापि इत्संज्ञा, इत्सम्यकवर्णः यदि पाणिनिना वार्तिककारेण वा योजितः चेत् किमपि प्रयोजनं भवति. प्रयोजनं विना इत्संज्ञा न क्रियते इति सामान्यनियमः. सर्वत्रापि अल्पाक्षरत्वात् सूत्राणां
इत्संज्ञा यदि अस्ति तस्य किञ्चित् प्रयोजनं भवति. अत्र डवतु इत्यत्र डकारः इत्संज्ञकः योजितः, तस्य किमपि प्रयोजनं नास्ति. यदि टिलोपः नाङ्गीक्रियते, भसंज्ञा नास्ति इत्यतः टिलोपः न भवति इत्युच्यते चेत् अत्र डित् करणं व्यर्थं भवति, तत्तु न शक्यते. अत एव डित्वसामर्थ्यात् विशिष्य प्रयत्नेन डकारः इत्सम्यकः तत्र योजितः इति कारणेन अभस्यापि, नाम भसंज्ञा नास्ति चेदपि टेः इत्यनेन टिलोपः भवति इत्यर्थः. तत्र टेः इति सूत्रं वस्तुतः भादिकारे न भवेत्. भसंज्ञकं वा भवतु, भसंज्ञरहितं वा भवतु, यदि प्रत्ययः डित् अस्ति तर्हि टिलोपः निश्चयेन भवति. बहुत्र दृश्यते अस्माभिः इदम्. एवम् अत्र टिलोपे कृते भ अवत्, तदा भवत् इति तकारान्तं प्रातिपदिकं निष्पद्यते. अयमेव शब्दः सर्वादिगणे त्यद् तद् यद् एतद् इदम् अदस् एकद्वि युष्मद् अस्मद् भवतु किम् इत्यत्र भवतु इत्युक्ते अयमेव. तत्र डवतु इत्यत्र इत्सम्यकम् उकारमपि संयोज्य पाणिनिना भवतु इति शब्दः पठितः. किमर्थम् इति चेत् अग्रे वयं पश्यामः शत्रन्तः भवच्छब्दः अपि अस्ति. तस्मात् पृथक् डवत्वन्तः शब्दः एव सर्वनामसंज्ञकः इति बोधयितुं पाणिनिना तत्र भवतु इति निर्देशः कृतः अस्ति. एवञ्च औणादिकः डवतु प्रत्ययान्तः भवत् शब्दः सर्वनामसंज्ञकः अस्ति. अस्य रूपाणि कथं भवन्ति इति यदा पश्यामः, भवान् भवन्तौ भवन्तः, भवत् सुप्रत्ययः, अत्वसन्तस्य च अधातोः, अतु डवतु प्रत्ययः अस्ति अतः अयमपि अत्वन्तः अस्ति अतः उपधादीर्घः भवति भवात् स्. पुनः डवतु इत्यत्र उकारः इत्सम्यकः अतः सः उगित्, उगिरचां सर्वनामस्थाने धातोः इत्यनेन नुमागमः. भवान् त् स् हल्ङ्यादिना सुलोपः संयोगान्तलोपः भवान् इति प्रथमैकवचने रूपम्. भवन्तौ भवन्तः इत्यत्र तु नुमागमः दीर्घः नास्ति. सो सर्वनामसंज्ञकः भवच्छब्दः, तस्य सर्वाणि रूपाणि धीमच्छब्दवदेव भवन्ति, न कोऽपि विशेषः. सुप्रत्यये अत्वसन्तस्य इति उपधादीर्घः, ततः नुमागमः सुलोपतलोपौ. अन्यत्र सर्वनामस्थाने नुमागमः, पदान्ते जष्ट्वम्. दिस् इस् कम्प्लीट्लि सिमिलर् टु धीमच्छब्द. देर् इस् नो डिफ़रेन्स् इन् फार्म्स् आर् इन् प्रक्रिया. सर्वनामसंज्ञानिमित्तानि कार्याणि अपि सुबन्तरूपेषु क्वापि न भवन्ति. सर्वनामसंज्ञायाः प्रयोजनं तद्धितप्रत्ययेषु अस्ति. तद्धितेषु सर्वनामसंज्ञामाश्रित्य ये ये प्रत्ययाः विहिताः, ते प्रत्ययाः भवच्छब्दादपि भवन्ति इति सर्वनामसंज्ञायाः प्रयोजनं तत्रैव दृश्यते. अत्र सुबन्तरूपेषु सर्वनामसंज्ञायाः किमपि प्रयोजनं नास्ति, धीमच्छब्दवद् रूपाणि भवन्ति. अधुना अन्यः भवच्छब्दः शत्रन्तस्य भवन्. भूधातोः शत्रुप्रत्ययः क्रियते. लटश्चतुशानचौ अप्रथमासमानाधिकरणे इति सूत्रमस्ति. भूधातोः वर्तमानार्थे लट्लकारः, तस्य स्थाने शत्र इति प्रत्ययः भवति. तत्र भवत् इति तकारान्तं प्रातिपदिकं तत्रापि निष्पद्यते. शत्रुप्रत्ययः उगित् इत्यतः अत्रापि नुमागमः भवति. हल्ङ्यादिना सुलोपः तलोपः भवन् इति रूपम्. कः भेदः? अत्वसन्तस्य च धातोः इत्यस्य प्रसक्तिः अत्र नास्ति. अत्वन्तः अतु इति प्रत्यये भवेत्, अत्र तु अत्र इत्यस्ति शत्र. अत्वन्तं नास्ति इत्यतः उपधादीर्घः न भवति. भवन् भवन्तौ भवन्तः इति रूपाणि भवन्ति. तर्हि अयम् अन्यः शत्रन्तः भवत् शब्दः, यः अस्ति सः इत्यर्थः, वर्तमानकालार्थः तत्र बोध्यते.
तत्र सर्वत्रापि सर्वनामस्थाने नुमागमः क्वापि दीर्घः नास्ति परसंज्ञायां जष्टुं सर्वाणि शत्र प्रत्ययान्तानि प्रातिपदिकानि यथा पचत् पचन् पचन्तौ पचन्तः कुर्वन् कुर्वन्तौ कुर्वन्तः इत्यादीनां रूपाणि एवमेव भवन्ति उभयोः भवच्छब्दयोः एकस्मिन्नेव रूपे भेदः कुत्र इति चेत् प्रथमैकवचने तत्र भवान् इति अत्वसन्तस्य च धातोः इत्यनेन दीर्घः अत्र दीर्घः नास्ति अन्यत्र सर्वत्रापि रूपाणि समानानि प्रक्रियापि समानरीत्यैव भवति भातेर्डवतुः डित्वसामर्थ्यादभस्य पिटेर्लोपः भवान् भवन्तौ भवन्तः शत्रन्तस्य भवन् अग्रिमपाठे वयम् इतोपि केषाञ्चन तकारान्तानां रूपाणि पश्यामः एवं पकारान्तः एक एव शब्दः तत्र स्वीक्रियते तस्यापि रूपाणि कथं सिद्ध्यन्ति इति पश्यामः येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्